यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिताहिया सर्वविद्यास्वरूपान्तां सारदां प्रणमाम्यहम्। माया कल्पितमादता मुखपुरुषाद्वैतप्रपञ्चाश्रयः सत्यज्ञानसुखात्मकश्रुतिशिखोत्थाखण्डधीगोचरः मिथ्याबन्धविधूननेन परमानन्दैकदानात्मकं मोक्षं प्राप्तैव स्वयं विजयते विष्णुर्विकल्पोज्झितः। द्वितीयमिथ्यात्वं चिन्त्यते इतः परं। तत्र प्रथममिथ्यात्वविचारावसरे विप्रतिपत्तिः यदा चिन्तिता किल तदा एव अस्य मिथ्यात्वस्य अपेक्षितं परिष्करणं कृतं। किम् अस्ति इति एकवारं स्मारयामि। प्रतिपन्नोपाधौ त्रैकालिकनिषेधप्रतियोगित्वं वा मिथ्यात्वम्? प्रतिपन्न उपाधिः इत्यस्य अर्थः कः उक्तः इत्युक्ते स्वप्रकारकप्रतीतिविशेष्यनिष्ठः यः अत्यन्ताभावः त्रैकालिकनिषेधः। प्रतिपन्नोपाधि नाम स्वप्रकारक प्रतीति विशेष्य निष्ठः यः त्रैकालिक निषेधः तत् प्रतियोगित्वम् इति सर्वस्य अपि अर्थः भविष्यति। तत्र सप्तम्यर्थः वृत्तित्वं। प्रतिपन्न उपाधिः इत्यस्य अर्थः स्वप्रकारक प्रतीति विशेषः। स्वपदेन कः पदार्थः स्वीकार्यः? यस्य मिथ्यात्वं निरूपणीयमस्ति सः पदार्थः स्वपदेन स्वीकर्तव्यः। शुक्तिरूपे यदि वयं मिथ्यात्वं समन्वेतुं प्रयत्नं कुर्मश्चेत् स्वपदेन शुक्तिरूप्यं स्वीकर्तव्यं। स्वप्रकारकप्रतीतिविशेषः, स्वप्रकारकप्रतीतिः इदं रजतम् इति प्रतीतिः। स्वप्रकारकप्रतीतिः केन सम्बन्धेन रजतम् इदं पदार्थे प्रकारः भवति? तादात्म्यसम्बन्धेन। तथा च स्वप्रकारकप्रतीतिविशेषः भवति इदं पदार्थः नाम शुक्तिका। तद्वृत्तिः यः त्रैकालिकनिषेधः नाम नेदं रजतम् इति बाधेन निश्चितः यः निषेधः अबोधितः निषेधः तादृशनिषेधप्रतियोगित्वं रजते अस्ति। इदमेव रजते विद्यमानं मिथ्यात्वं। किन्तु एतावता पर्याप्तं नास्ति। तत्र प्रकारतावच्छेदकप्रतियोगितावच्छेदकसम्बन्ध ऐक्यं विवक्षणीयम्। अन्यथा सम्बन्धभेदमादाय सम्बन्धान्तरेण अभावमादाय सम्बन्धान्तरेण प्रकारमादाय अतिप्रसङ्गः स्यात्। अतः किं वक्तव्यमस्ति? तादात्म्यसम्बन्धावच्छिन्न प्रकारतानिरूपित विशेष्यतावन्निष्ठ अत्यन्ताभावीय तादात्म्यसम्बन्धावच्छिन्न प्रतियोगित्वम् इति मिथ्यात्वस्य स्वरूपं पर्यवस्यति। इतः परम् इदं पूर्वमेव परिष्कृतम्। इदानीम् एतादृशमिथ्यात्वस्वरूपनिर्वचने सति काश्चन आशङ्काः न्यायामृतकारैः नाम द्वैतिभिः पूर्वपक्षिभिः क्रियन्ते। ताः इदानीम् उच्यन्ते। ननु प्रतिपन्नोपाधौ त्रैकालिकनिषेधस्य तात्विकत्वे अद्वैतहानिः, प्रातिभासिकत्वे सिद्धसाधनम्, व्यावहारिकत्वेपि तस्य बाध्यत्वेन तात्विकसत्त्व अविरोधितया अर्थान्तरम्, अद्वैतश्रुतेः अतत्त्वा आवेदकत्वञ्च, तत्प्रतियोगिनः अप्रातिभासिकस्य प्रपञ्चस्य पारमार्थिकत्वञ्च स्यात्। एतावन्तः दोषाः तैः गणितः। पश्यन्तु, प्रतिपन्नोपाधौ नाम स्वप्रकारकप्रतीतिनिष्ठः यः त्रैकालिकनिषेधः नाम अत्यन्ताभावः, सः तात्विकः वा व्यावहारिको वा प्रातिभासिको वा
इति त्रेधा विकल्पः तात्विकः नाम पारमार्थिकः इत्यर्थः प्रातिभासिकः नाम शुक्तिरूप्यादिवत् प्रतीति सत्ता समकाल सत्तावान् प्रातिभासिकः व्यावहारिकः नाम व्यवहारकाले अबाध्यमानः ब्रह्मज्ञान इतर अबाध्यः ब्रह्मज्ञानमात्र बाध्यः यः भवति सः व्यावहारिकः इति उच्यते। तर्हि अयं मिथ्यात्वशरीरघटकीभूतः प्रतिपन्नोपाधो विद्यमानः अत्यन्ताभावः सः यदि पारमार्थिकः इति स्वीकृतं चेत् किं भवेत्? अद्वैतहानिः। कथं पारमार्थिकत्वे अद्वैतहानिः? ब्रह्म एकं पारमार्थिकमस्ति, अयम् अभावः अपि एकः पारमार्थिकः, तर्हि पारमार्थिकं द्वयमागतं, तर्हि अद्वितीयं पारमार्थिकं ब्रह्म अस्ति इति न, अद्वितीयं न, सद्वितीयं जातं, पारमार्थिकः एकः अभावोऽपि लब्धः, अतः सः पारमार्थिकः इति स्वीकर्तुं न शक्यते। भवतु, तर्हि प्रातिभासिकः इति स्वीक्रियतां। प्रातिभासिकत्वे सिद्धसाधनं कथं? प्रातिभासिकत्वे सिद्धसाधनं, सिद्धसाधनम् इत्यस्य कः अर्थः इति ज्ञातवन्तः भवन्तः प्रायः। अनुमानात् प्राक् यत् प्रतिपक्षिणः कृते साध्यं साधयितुं प्रवृत्तं तद्यदि तस्य सिद्धं स्यात् अनुमानात् प्रागेव तदा सिद्धसाधनमिति दोषः उच्यते। इदानीं वेदान्तिना किल द्वैतिनः कृते प्रपञ्चे मिथ्यात्वं साधयितुं प्रवृत्तं, तादृशमिथ्यात्वघटकीभूतः अभावः एव इदानीं पारमार्थिको वा प्रातिभासिको वा व्यावहारिको वा इति विकल्प्य दूष्यमानः अस्ति। तर्हि तस्य प्रातिभासिकत्वस्वीकारः अयं द्वैतिनाम् इष्टः। किमर्थम् इष्टः इत्युक्ते ते किं वदन्ति? द्वैतिनः किं वदन्ति? वेदान्ति किल मिथ्यात्वं प्रपञ्चस्य साधयति, वयं तु प्रपञ्चस्य पारमार्थिकसत्त्वमेव स्वीकुर्मः, वस्तुतः प्रपञ्चः अस्ति इत्येव स्वीकुर्मः, द्वैतिनां सः एव सिद्धान्तः। तर्हि वस्तुतः यः पारमार्थिकः प्रपञ्चः अस्ति, तत्रैव यदि अयं प्रपञ्चः नास्ति इति वेदान्ती साधयितुं प्रवृत्तश्चेत् तत्र वेदान्तिनः मिथ्यात्वग्रहघटकीभूतः यः अभावविषयकः ग्रहः सः कीदृशः स्यात्? भ्रान्तिरूपः एव स्यात्। नाम यत्र वस्तुतः पारमार्थिकत्वम् अस्माभिः अङ्गीकृतं तत्र भवताम् एवं भ्रान्तिः इदं मिथ्या इति। तर्हि भ्रान्तिविषयीभूतः पारमार्थिकप्रतियोगिमति भ्रान्त्या विषयीक्रियमाणः यः अभावः सः कीदृशः स्यात्? प्रातिभासिकः एव। यथा अस्माकं भ्रान्त्या विषयीक्रियमाणं रजतं कीदृशं भवति? प्रातिभासिकं। तद्वदेव अत्रापि प्रपञ्च सत्यप्रपञ्च अधिकरणे वा अधिष्ठाने वा यः अद्वैतिना मिथ्यात्वघटकीभूतः अभावः अस्ति इति उच्यते सः कीदृशः अभावः स्यात्? भ्रान्तिविषयीकृतः प्रातिभासिकः। तर्हि सः अभावः अस्ति चेत् अस्तु, प्रातिभासिक अभावस्वीकारे प्रपञ्चस्य मिथ्यात्वसिद्धिः न स्यात्। सिद्धसाधनमिति भवेत् अथवा अर्थान्तरमपि भवेत्। कथम् अर्थान्तरं भविष्यति इत्युक्तौ एतादृशप्रातिभासिक अभावघटितमिथ्यात्वं यदि वेदान्ती साधयिष्यति तर्हि तत् प्रतियोगिनः मिथ्यात्वसाधकं न भविष्यति। भ्रान्तिविषयीभूत अभावप्रतियोगित्वं न मिथ्यात्वसाधकं। तत्र स्वविरोधी स्व अधिकसत्ताक वा स्वान्यूनसत्ताक अभावप्रतियोगित्वमेव मिथ्यात्वं साधनीयं। स्वपदेन यत्र मिथ्यात्वं स्थापनीयं सः पदार्थः सः यदि घटपटादिः तर्हि तद् अन्यूनसत्ताकः अयम् अभावः भवति वा प्रपञ्चस्य न भविष्यति। कुतः? सः प्रातिभासिकः न्यूनसत्ताकः एव भविष्यति। अतः सिद्धसाधनं यथा दोषः भवति तद्वत् अर्थान्तरमपि दोषः भविष्यति। अर्थान्तरं नाम किम्? अभिमत अर्थस्य असिद्धिः, अनभिमत अर्थस्य सिद्धिः। इदानीमत्र अनभिमतमेव किञ्चित् सिद्ध्यति अथवा अभिमतं स्वविरोधी
वा स्वान्यून सत्ताक अभाव प्रतियोगित्व रूपं मिथ्यात्वं साधयितुं न शक्यते। तरी द्वौ अपि कल्पौ गतौ नाम मिथ्यात्व घटकीभूत अभावस्य पारमार्थिकत्वं स्वीकर्तुं न शक्यते, प्रातिभासिकत्वमपि स्वीकर्तुं न शक्यते। भवतु तर्हि व्यावहारिकत्वं स्वीकुर्वन्तु। तदा उच्यते प्रातिभासिकत्वे सिद्धसाधनं व्यावहारिकत्वेपि तस्य बाध्यत्वेन तात्विकसत्त्व अविरोधितया अर्थान्तरम्। इदानीं किमुच्यते, मिथ्यात्वघटकीभूतः अयम् अभावः यदि व्यावहारिकः चेत् व्यावहारिकत्वं नाम वेदान्तसिद्धान्ते किमिष्टं? ब्रह्मज्ञानबाध्यत्वं। ब्रह्मज्ञान इतर अबाध्यत्वं नाम ब्रह्मज्ञानबाध्यत्वम् इत्येव व्यावहारिकत्वं पर्यवस्यति। तर्हि अयं मिथ्यात्वघटकीभूतः अभावः बाध्यते भवतु। तर्हि यः बाध्यः पदार्थः सः कथं तात्विकसत्त्वविरोधी भविष्यति? नाम बाध्यपदार्थेन सह तात्विकसत्त्वविशिष्टप्रपञ्चस्य विरोधः एव नास्ति। नाम व्यावहारिकः अभावः इदानीं पारमार्थिकप्रपञ्चापेक्षया न्यूनसत्ताकः एव जातः, यथा प्रातिभासिकः तथा तथा च तेन सह अपि विरोधः न आयातः इति कृत्वा स्वविरोधि अत्यन्ताभावप्रतियोगित्वरूपं मिथ्यात्वं प्रपञ्चस्य न सिद्ध्यति इति कृत्वा अर्थान्तरम्। अनन्तरम् इतोपि तस्मिन्नेव कल्पे दोषः, नाम व्यावहारिकः अयं मिथ्यात्वघटकीभूतः अभावः स्वीक्रियते चेत् इतोपि एकः दोषः कः? अद्वैतश्रुतेः अतत्त्वावेदकत्वञ्च। कुतः अद्वैतश्रुतेः अतत्त्वावेदकत्वं? नाम नेति नेति इति श्रुतिः प्रपञ्चे निषेधं, ब्रह्मणि प्रपञ्चस्य निषेधं बोधयति किल। तर्हि सः निषेधः इदानीं कीदृशः? बाधितः। निषेधः बाध्यते तत्त्वज्ञानेन। तर्हि तत्त्वज्ञानेन बाध्यमानः यः पदार्थः तं पदार्थं श्रुतिः बोधयति, निषेधं बोधयति। तर्हि किं जातं? बाधितार्थबोधकत्वात् श्रुतेः अद्वैतश्रुतेः नाम अद्वैतबोधकश्रुतेः अतत्त्वा अवेदकत्वञ्च अप्रामाण्यं स्यात्। इतोपि एकः दोषः, तत्प्रतियोगिनः अप्रातिभासिकस्य, तत्प्रतियोगिनः नाम इदानीं यः व्यावहारिकः मिथ्यात्वघटकीभूतः अभावः अङ्गीकृतः तादृश अभावप्रतियोगिनः प्रपञ्चस्य, सः प्रपञ्चः कीदृशः? बाध्य अभावप्रतियोगी प्रपञ्चः कीदृशः भवितुमर्हति? व्यावहारिकः अभावः बाध्यः। तर्हि बाध्य अभावप्रतियोगी यः प्रपञ्चः सः प्रातिभासिकः इति तु वक्तुं न शक्यते। प्रातिभासिकः इति वक्तुं न शक्यते। तर्हि कः भवेत्? अन्ततः नाम परिशेषात् पारमार्थिकः एव स्यात्। तत्प्रतियोगिनः अप्रातिभासिकस्य प्रपञ्चस्य नाम प्रातिभासिकव्यतिरिक्तस्य, प्रातिभासिकः एव सः इति स्वीकर्तुं न शक्यते। कुतः प्रातिभासिकः एव इति स्वीकर्तुं न शक्यते? अयं व्यवहारकाले बाधितः न भवति, ब्रह्मज्ञान इतरबाध्यः न भवति, यतः अप्रातिभासिकस्य तस्य पारमार्थिकत्वमेव स्यात् इति अनेके दोषाः उद्भावितः। इति चेत् न प्रपञ्चनिषेधाधिकरणीभूत ब्रह्म अभिन्नत्वान्निषेधस्य तात्विकत्वेपि न अद्वैतहानिकरत्वम्। इदानीं पश्यन्तु, प्रथमपक्षः आसीत् सः मिथ्यात्वघटकीभूतः अभावः तात्विको वा नाम पारमार्थिको वा, पारमार्थिकत्वे अद्वैतहानिः इति उक्तमासीत्, न अद्वैतहानिः, सः पारमार्थिकः इत्येव स्वीक्रियताम्। इदं तु सिद्धिकाराणां मतं, प्रपञ्चनिषेधाधिकरणीभूत। प्रपञ्चनिषेधः कुत्र क्रियते? ब्रह्मणि क्रियते। तर्हि प्रपञ्चनिषेधाधिकरणीभूतं यद्ब्रह्म तादृशब्रह्म अभिन्नत्वात् कस्य? निषेधस्य। अयं ब्रह्मणः स अभिन्नः, निषेधः
कुतः इत्युक्ते कल्पित पदार्थस्य अभावः अधिष्ठानस्वरूपः इति वेदान्तसिद्धान्तः। कल्पित अभावस्य निषेधः अयम् अधिष्ठानस्वरूपः। तदपेक्षया अतिरिक्तः कोऽपि पदार्थः तत्र नास्ति। तथा च इदानीम् अयं द्वितीयः कश्चन पारमार्थिकः ब्रह्मापेक्षया पदार्थः स्यात् चेत् अद्वैतव्याघातः इति अभविष्यत्। किन्तु अयं तु ब्रह्मस्वरूपः एव इति कृत्वा अद्वैतहानिकरत्वं नास्ति। प्रपञ्चनिषेधाधिकरणीभूतब्रह्माभिन्नत्वान्निषेधस्य तात्विकत्वेऽपि न अद्वैतहानिकरत्वम्, न च तात्विकाभावप्रतियोगिनः प्रपञ्चस्य तात्विकत्वावृत्तिः। इदानीं तस्य उपरि दोषः पुनः उद्भाव्यते। प्रपञ्चः प्रपञ्चस्य निषेधः ब्रह्मस्वरूपः तात्विकः इति भवता स्वीकृतं, तर्हि तात्विकाभावप्रतियोगीपदार्थः अपि तात्विक एव भविष्यति। तात्विकाभावप्रतियोगिनः तात्विकत्वम् इति काचन व्याप्तिः स्वीकृता, तस्य मिथ्यात्वं नास्ति। तात्विकस्य अभावस्य प्रतियोगी कश्चन भवति चेत् सः तात्विकः एव। यदि सः मिथ्याप्रतियोगिकः स्वीकृतः चेत् मिथ्याप्रतियोगिकत्वेन रूपेण तस्य मिथ्यात्वमेव स्यात्। तर्हि ब्रह्मणः मिथ्यात्वप्रसङ्गः भवेत्, न तु अभावस्य। कुतः अभावः ब्रह्मस्वरूपः इति स्वीकृतं, तर्हि ब्रह्मणः मिथ्यात्वप्रसङ्गः स्यात्। अतः सः अभावः यदि पारमार्थिकः चेत् तत् प्रतियोगी अपि पारमार्थिकः। किमर्थं? निरूपकस्य मिथ्यात्वे निरूप्यस्य सत्यत्व असम्भवात्। यदि निरूप्यपदार्थः मिथ्याभूतः प्रपञ्चः चेत् निरूपकः अयम् अभावः सत्यः इति वक्तुं न शक्यते। भवतां तु अपेक्षते पारमार्थिकः ब्रह्मस्वरूपः इत्येव स्वीकृतं भवता, अतः अत्र अपि भवतां कृते क्लेशः भवति इति वदति पूर्वपक्षी। न च तात्विकाभावप्रतियोगिनः प्रपञ्चस्य तात्विकत्वापत्तिः। तात्विकाभावः इदानीं तत्र दोषखण्डनं क्रियते। तात्विकाभावप्रतियोगिनी शुक्तिरजतादौ कल्पिते व्यभिचारात्, नाम तात्विकाभावप्रतियोगी अपि तात्विकः एव इति नियमो नास्ति। इदं रजतम् इति भ्रमस्थले अस्माभिः तत्रैव नेदं रजतम् इति निषेधेन यः अभावः अवगम्यते, सः अभावः कीदृशः? तात्विकः। तात्विक अभावप्रतियोगी कः पदार्थः? शुक्तिरूप्यं नाम प्रातिभासिकं रजतं, नाम बाधितं नाम मिथ्याभूतं कल्पितं। तथा च अभावः तात्विकः किन्तु प्रतियोगी निरूपकस्तु अतात्विकः, अतः इयं व्याप्तिः नास्ति। तात्विक अभावस्य प्रतियोगी अपि तात्विकः एव। तात्विकाभावप्रतियोगिनी शुक्तिरजतादौ कल्पिते व्यभिचारात्, तात्विकाभावप्रतियोगित्वम् अस्ति किन्तु तात्विकत्वं नास्ति। यत्र यत्र तात्विकाभावप्रतियोगित्वं तत्र तात्विकत्वम् अथवा इति वक्तव्यं, किन्तु तात्विकाभावप्रतियोगित्वम् अत्र अस्ति, तात्विकत्वं तु नास्ति इति व्यभिचारः। अतात्विकः एव वा निषेधो अयम्? तात्विकः इत्येव स्वीक्रियतां, तात्विकः इति मास्तु। नाम ब्रह्मस्वरूपः इति निषेधः स्वीक्रियते तदा तात्विकत्वादिकं, वस्तुतः तथा अत्र विवक्षा नास्ति। अतात्विकः एव वा अयं निषेधः अस्तु। अतात्विकत्वेऽपि न प्रातिभासिकः किन्तु व्यावहारिकः अयमेव वेदान्तसिद्धान्तः। नाम ब्रह्मस्वरूपनिषेधप्रतियोगित्वं प्रपञ्चे निरूपणीयमिति नास्ति, तद् निरूपयितुं न शक्यते। कुतः? अभावस्य सप्रतियोगित्वं ब्रह्म अभेदः प्रतियोगिनिरूपकत्वेन रूपेण अभावस्य वक्तुं न शक्यते। विशिष्टवेषेण सः अभावः अतिरिक्तः एव। यत्र प्रपञ्चनिरूपकत्वं भवति, प्रपञ्चप्रतियोगिकत्वं यस्मिन् अभावे भवति, तत् स्वरूपम् अधिकरणमात्रं ब्रह्मणा सह अभिन्नं, विशिष्टः अभावः ब्रह्मणा सह अभिन्नः इति नास्ति। अतः अयमेव कल्पः अतात्विकः एव अयम् अभावः भवतु। अतात्विकत्वे अपि
प्रातिभासिकः इति स्वीकर्तुं न शक्यते। तर्हि अस्माकं मते ब्रह्मस्वरूपः इति एकः पक्षः स्वीकर्तुं शक्यते, अथवा व्यावहारिकः मिथ्यात्वघटकीभूतः अभावः इत्यपि एकः पक्षः स्वीकर्तुं शक्यते। अनयोर्मध्ये एव कश्चन पक्षः अङ्गीकरणीयः। तथा च व्यावहारिकत्वस्वीकारे तेन दोषः कः उक्तः आसीत्? अर्थान्तरं स्याद् इति कश्चन दोषः उक्तः। अद्वैतश्रुतेः अतत्त्वावेदकत्वं स्याद् इति उक्तं। तत्प्रतियोगिनः अप्रातिभासिकस्य प्रपञ्चस्य पारमार्थिकत्वं स्याद् इति दोषः उक्तः आसीत्। ते दोषाः इतः परं वारणीयः। अतात्विकत्वेपि न प्रातिभासिकः। अतात्विकः नाम बाध्यमानः, मिथ्याभूतः इत्यर्थः। तात्विकं न मिथ्याभूतम्, अतात्विकं नाम मिथ्याभूतम् इत्यर्थः। न प्रातिभासिकः किन्तु व्यावहारिकः। तर्हि पूर्वोक्ताः दोषाः न च तर्हि निषेधस्य बाध्यत्वेन तात्विकसत्त्व अविरोधित्वादर्थान्तरमिति। निषेधः बाध्यमानः अस्ति, तर्हि सः तात्विकसत्त्वविरोधी न भविष्यति। प्रपञ्चस्य तात्विकसत्त्वेन सह विरोधो न भवति। किमर्थं न भवति इत्युक्ते येन सह विरोधः वक्तव्यः प्रपञ्चेन सह, तदपेक्षया अन्यूनसत्ताकः अभावः एव विरोधी इति वक्तव्यम्। अयन्तु न्यूनसत्ताकः एव भवति, अतः अनेन सह विरोधः वक्तुं न शक्यते। तथा च अर्थान्तरं स्यात् नाम अन्यूनसत्ताक अभावप्रतियोगित्वरूपं मिथ्यात्वं न सिद्धं। न्यूनसत्ताक अभावप्रतियोगित्वरूपमेव मिथ्यात्वं सेत्स्यति, तत्तु प्रयोजनवन् न भविष्यति। न च तर्हि निषेधस्य बाध्यत्वेन तात्विकसत्त्व अविरोधित्वादर्थान्तरमिति वाच्यं स्वाप्नार्थस्य स्वाप्ननिषेधेन बाधदर्शनात्। इदानीं किम् उच्यते? अधिकसत्ताकत्वं बाधकत्वे विरोधित्वे, इदानीं तेषां मतम् अधिकसत्ताकत्वं, मया तु स्वसिद्धान्तः उक्तः, अस्मत्सिद्धान्तः अन्यूनसत्ताकत्वं, तत् परिष्कृत्य अग्रे उच्यते। तेषां मते तु प्रतियोगिनः अपेक्षया अधिकसत्ताकः अभावः भवति चेदेव सः प्रतियोगिनी विरोधं सम्पादयिष्यति। अयं तु न्यूनसत्ताकः, अतः प्रतियोगिनः सह विरोधसम्पादकः न। तत्र व्यभिचारः उच्यते स्वाप्नार्थस्य स्वाप्ननिषेधेन बाधदर्शनात्। निषेधस्य बाध्यत्वं पारमार्थिकसत्त्वाविरोधित्वे न तन्त्रम्। नाम निषेधः कश्चन बाध्यः भवति इति कृत्वा सः विरोधी न भवति इति न उच्यताम्। तथा उच्यमाने स्वप्ने अस्माकं किञ्चित् गजादिभ्रमः जातः, तत्रैव अनन्तरं नायं गजः इति तस्य निषेधज्ञानं जातम्। इदानीम् अनेन निषेधेन पूर्वदृष्टस्य गजस्य विरोधः अस्ति वा न वा? अवश्यमस्ति। इदानीं यदा नायं गजः इति निषेधधीः जायते, तत्काले गजदर्शनं भवति वा, गजसत्ता वा तत्र अस्ति वा? नास्ति। किन्तु परिदृश्यमानः, स्वप्ने परिदृश्यमानः यः गजः सः अपि प्रातिभासिकः, तत्र गजनिषेधः यः अस्ति सोपि प्रातिभासिकः। तर्हि उभयमपि बाध्यं, स्वाप्नमिति कृत्वा उभयमपि बाध्यं। तर्हि निषेधस्य बाध्यमानत्वं तत्र अस्ति, तथापि प्रतियोगिना सह विरोधः तस्य अस्ति। अतः निषेधस्य बाध्यत्वं पारमार्थिकसत्त्व अविरोधित्वे न तन्त्रम्। पारमार्थिकसत्त्व निषेधः तत्र बाध्यः अस्ति इति कृत्वा गजः पारमार्थिकः इति स्वीकर्तुं शक्यते वा? न स्वीकर्तुं शक्यते। तर्हि किं तन्त्रम्? निषेधस्य बाध्यत्वं पारमार्थिकसत्त्व अविरोधित्वेन तन्त्रं चेत् किं तन्त्रं? किन्तु निषेध्यापेक्षया न्यूनसत्ताकत्वं, निषेध्यापेक्षया न्यूनसत्ताकत्वम् अभावस्य अस्ति चेत् सः निषेध्यविरोधी न भविष्यति। निषेध्यः नाम प्रतियोगिपदार्थः। नेदं रजतम् इत्यत्र अस्माभिः रजतं निषिध्यते, तदेव निषेध्यमिति उच्यते। तर्हि कस्य अभावप्रतियोगित्वं? निषेध्यस्य अभावप्रतियोगित्वं किल सिषाधयिष्यतम्। अतः निषेध्यपदार्थः यत्र अस्माभिः मिथ्यात्वं स्थापनीयं साधनीयं सः एव प्रतियोगीभूतः। तर्हि प्रतियोगिनः पारमार्थिकत्व अविरोधित्वे अभावः कथं भूतः भवेत्? प्रतियोगिनः अपेक्षया प्रतियोगि
नाम प्रतियोगी प्रतियोगिनः अपेक्षया न्यूनसत्ताकत्वमेव अभावस्य प्रतियोगिनः पारमार्थिकत्व अविरोधी प्रकृते च तुल्यसत्ताकत्वात्। प्रकृते इत्यस्य कः अर्थः? प्रपञ्चे कथं न विरोधित्वं प्रकृते च तुल्यसत्ताकत्वात् कथं न विरोधित्वम् इति उक्तौ। पश्यन्तु यं यः प्रपञ्चः अस्ति सः ब्रह्मज्ञान इतर बाध्यः न भवति, ब्रह्मज्ञानेनैव बाध्यः। तर्हि ब्रह्मज्ञानमात्र बाध्यः यः पदार्थः, इदम् अस्माभिः ब्रह्मज्ञानेतर अबाध्यत्वम् इति यदस्ति किल तत् किं? व्यावहारिकत्वम् इति उच्यते। ब्रह्मज्ञानापेक्षया अतिरिक्तः व्यवहारकालीनसत्तावत्त्वम् अज्ञातसत्ताकत्वं वा इति स्वीक्रियताम्। इदं सर्वं व्यावहारिकत्वं स्वीकर्तुं शक्यते। तर्हि प्रपञ्चः व्यावहारिकः इति तु अस्मत्सिद्धान्तः। प्रपञ्चः यथा व्यावहारिकः तद्वत् मिथ्यात्वघटकीभूतः यः प्रपञ्चस्य अभावः सोपि व्यावहारिकः भवतु इति पक्षः चलति किल, तस्मिन् पक्षे एव विचारः क्रियमाणः अस्ति। तर्हि प्रपञ्चः व्यावहारिकः चेत् मिथ्यात्वघटकीभूतः यः प्रपञ्चस्य अभावः सोपि व्यावहारिकः, तर्हि द्वयोः सत्ता कीदृशी? व्यावहारिकी सत्ता। तर्हि द्वयोः मध्ये विद्यमानाया सत्ता सा व्यावहारिकी सत्ता इति समसत्ताकत्वं द्वयोरागतम्। निषेध्यापेक्षया न्यूनसत्ताकत्वम् अभावस्य आगतं वा? न आगतम्। तर्हि निषेध्यापेक्षया न्यूनसत्ताकत्वे एव प्रतियोगिनः पारमार्थिकसत्त्व अविरोधी भविष्यति अभावः। अयं तु निषेध्यसमसत्ताकः जातः इति कृत्वा अवश्यं पारमार्थिकत्वविरोधी भविष्यति। तथा च मिथ्यात्वघटकीभूतस्य अभावस्य व्यावहारिकत्वस्वीकारे प्रपञ्चस्य पारमार्थिकत्वव्याघातः भविष्यति, पारमार्थिकत्व अविरोधित्वं वक्तुं न शक्यते। किन्तु निषेधस्य बाध्यत्वं पारमार्थिकतत्व अविरोधित्वेन तन्त्रं, किन्तु निषेध्यापेक्षया न्यूनसत्ताकत्वं प्रकृते च तुल्यसत्ताकत्वात् कथं न विरोधित्वम्? अवश्यं विरोधित्वमस्ति इत्यर्थः। न च निषेधस्य निषेधे प्रतियोगिसत्त्वापत्तिः इति वाच्यम्। इदानीं यः व्यावहारिकः निषेधः स्वीकृतः किल सः अपि तत्त्वज्ञानेन बाध्यते, नाम तस्यापि निषेधः नेति नेति इति श्रुत्या क्रियते। कुतः? सोऽपि दृश्यः। तर्हि यो यः दृश्यः पदार्थः सः सर्वोऽपि नेति नेति इति श्रुत्या निषेद्धव्यः। निषिध्यते च तथा च मिथ्यात्वघटकीभूतप्रपञ्च अभावस्य यदि नेति नेति इति श्रुत्या प्रपञ्चे ब्रह्मणि निषेधः क्रियते चेत्, इदानीम् अस्माकं पश्यन्तु भूतलादौ अत्र घटो नास्ति इति प्रतीत्या घटनिषेधः अवगम्यते। अत्र घट अभावो नास्ति इति निषिद्धं चेत् किम् अवगन्तव्यं? घटः अस्ति इति अवगन्तव्यं। घटनिषेधस्य निषेधः नाम घटः। तर्हि यत्र घटनिषेधः निषिध्यते तत्र घटसत्ता आयाति, तद्वत् प्रकृते प्रपञ्चनिषेधोऽपि दृश्यः इति कृत्वा नेति नेति इति श्रुत्या ब्रह्मणि निषिध्यते चेत् प्रपञ्चनिषेधस्य निषेधे प्रपञ्चसत्त्वापत्तिः स्यात्, पुनः ब्रह्मणि प्रपञ्चः अस्ति इत्येव सिद्धेत्। तदेव उच्यते निषेधस्य निषेधे प्रपञ्चनिषेधस्य निषेधे प्रतियोगिसत्त्वापत्तिः नाम प्रपञ्चसत्त्वापत्तिः इति न च वाच्यम्। एवम् आशङ्का न कर्तव्या। तत्र हि निषेधस्य निषेधे प्रतियोगिसत्त्वम् आयाति, यत्र निषेधस्य निषेधबुद्ध्या प्रतियोगिसत्त्वं व्यवस्थाप्यते, निषेधमात्रं निषिध्यते। नाम निषेधस्य निषेधे प्रतियोगिसत्त्वं कुत्र आयाति तद्विषये अस्माभिः किञ्चित् चिन्तनीयम्। नाम निषेधः निषिद्धः इति एतावन्मात्रेण प्रतियोगिसत्त्वम् आयाति इति न वक्तव्यम्। किन्तु निषेधनिषेधे सति निषेधबुद्ध्या यदि यत्र प्रतियोगिसत्त्वं व्यवस्थाप्यते तत्रैव निषेधनिषेधे
प्रतियोगी सत्वम आयाति न तो यत्र कुत्रापि तत्र दृष्टान्तः उच्यते यथा रजते नेदम रजतम रजतम दृष्ट्वा एव नेदम रजतम इति कस्यचित् भ्रमः जातः नेदम रजतम नाम अयम् रजत निषेधः तेन अवगतः इदानीं नेदम रजतम इति प्रतीत्यायः रजत निषेधः अवगतः अयम् रजतस्य निषेधः तस्य निषेधः न इदम् अरजतम् इति कुर्मः न इदम् अरजतम् अरजतम् नाम रजतनिषेधो न तर्हि रजतनिषेधो निषिद्धः रजतनिषेधस्य निषेधे तत्र किम् आयाति प्रतियोगिसत्त्वम् आयाति नाम तत्र प्रतियोगिनः सत्त्वं व्यवस्थापयितुं शक्यते यत्र कुत्रापि न यथा रजते नेदम् रजतम् इति ज्ञानानन्तरम् इदं न अरजतम् इति ज्ञानेन रजतं व्यवस्थाप्यते तत्रैव निषेधस्य निषेधे प्रतियोगिसत्त्वमायाति न तु अन्यत्र इदानीं किमस्ति निषेधस्य निषेधः भवतु मा वा भवतु प्रतियोगिसत्त्वम् आयाति वा न आयाति वा इति अस्माभिः कदा विचारणीयं यद् निषिध्यते किल तद् निषेध्यतावच्छेदकं यदि प्रतियोगी निषेध साधारणं भविष्यति चेत् प्रतियोगिसत्त्वं न प्रसज्यते यदि निषेध्यतावच्छेदकम् उभय साधारणं न तदा एव प्रतियोगिसत्त्वम् आयाति पश्यन्तु अत्र घटाभावो नास्ति घटाभावो नास्ति इत्यत्र निषेध्यं किं घटाभावः निषेध्यतावच्छेदकं किं घटाभावत्वम् इदानीं निषेध्यतावच्छेदकं यद् घटाभावत्वं तत् घटे अस्ति वा नास्ति घटे नास्ति तर्हि यद् निषेध्यतावच्छेदक आक्रान्तं भवति तस्य निषेधः क्रियते तेन घटाभावाभावः सिद्ध्यति सः घटस्वरूपः तत्र प्रतियोगिसत्त्वस्वीकारे क्लेशः नास्ति किन्तु यत्र निषेध्यतावच्छेदकं प्रतियोगिनिषेधसाधारणं तत्र निषेधस्य निषेधे अपि प्रतियोगिनः सत्त्वापत्तिर्नायाति यतोहि प्रतियोगी अपि निषेध्यतावच्छेदक आक्रान्तः अस्माकं निषेध्यतावच्छेदकं किं भवति दृश्यत्वादिकं भवति मिथ्यात्वसाधकहेतुत्वेन यद्यद् उपन्यस्यते तत्सर्वं निषेध्यतावच्छेदकत्वेन स्वीकर्तुं शक्यते निरूप्यते यत्र तु प्रतियोगिनिषेधयोः उभयोरपि निषेधः तत्र न प्रतियोगिसत्त्वम् तदर्थं दृष्टान्तः उच्यते यथा यथा ध्वंससमये प्रागभावप्रतियोगिनोः उभयोः निषेधे नाम घटध्वंसावच्छिन्नः कपालः कश्चन अस्ति इति मन्यताम् यस्मिन् कपाले घटः ध्वस्तः अस्ति तादृशं कपालं स्वीकृत्य तस्मिन् कपाले घटस्य प्रागभावः अस्ति वा नास्ति घटः अस्ति वा नास्ति तर्हि तत्र कपाले घटध्वंसवति कपाले प्रतियोगिना प्रतियोगिप्रतियोग्यभावयोः प्रतियोगी घटः प्रतियोग्यभावः घटप्रागभावः अनयोः द्वयोरपि निषेधः कृतः तत्र इदानीं निषेधतावच्छेदकम् उभयत्वं प्रागभाव घट एतदुभयत्वम् उभयं नास्ति इति निषिद्धं तर्हि तादृश उभयत्वरूपनिषेध्यतावच्छेदक आक्रान्तं द्वयमपि न भविष्यति घटप्रागभावोऽपि नास्ति एवं घटोऽपि नास्ति तत्र पुनः प्रागभावस्य निषेधे सति प्रतियोगिनः घटस्य उन्मज्जनं स्यात् इति न विचारणीयमस्ति कुतः निषेध्यतावच्छेदकम् उभयसाधारणम् तद्वत् प्रकृते अपि अस्माकं नेति नेति इति श्रुत्या यन्निषिध्यते तन्निषेध्यतावच्छेदकं किं दृश्यत्वं तद्दृश्यत्वं प्रपञ्चे अपि अस्ति प्रपञ्चनिषेधेपि वर्तते अतः निषेध्यतावच्छेदक आक्रान्तं यद्यद् अस्ति तत्सर्वं निषिध्यते तर्हि किं जातम् इदानीं प्रतियोगिसत्त्वापत्तिर्नास्ति नाम निषेधः निषिद्धः इति कृत्वा प्रतियोगिसत्त्वमायाति इति न कुतः प्रतियोगिनः अपि निषेध्यत्वात् निषेध्यतावच्छेदक आक्रान्तत्वात् एवञ्च प्रकृतेपि निषेधबाधकेन प्रतियोगिनः प्रपञ्चस्य निषेधस्य च
बाधनात् न निषेधस्य बाध्यत्वेपि प्रपञ्चस्य तात्विकत्वम्। प्रकृते नाम नेति नेति इति श्रुत्या श्रुत्या ब्रह्मणि यः प्रपञ्चस्य नाम दृश्यस्य निषेधः क्रियते तत् निषेधबाधकं किम्। इदानीं निषेधस्य बाधकं नाम निषेधनिषेधकं नेति नेति इत्यादि श्रुतिः। तत् प्रतियोगिनः प्रपञ्चस्यापि प्रपञ्चस्य निषेधस्य च उभयोरपि बाधकं भवति। बाधनात् न निषेधस्य बाध्यत्वेपि प्रपञ्चस्य तात्विकत्वम्। उभयोरपि निषेध्यतावच्छेदकस्य दृश्यत्वादेः तुल्यत्वात्। तर्हि इदानीं निषेध्यतावच्छेदकं यद्दृश्यत्वं तदुभयसाधारणमिति कृत्वा द्वयोरपि निषेधः भवति। तावता निषेधनिषेधे सति प्रतियोगिसत्त्वापत्तिर्नायाति न च तात्विक। इदानीं सः दोषः उक्तः आसीत् तेन किं नेति नेति इति अद्वैतश्रुतेः अप्रामाण्यं स्यात् अतात्विकत्वं स्यात् अप्रामाण्यपतिः उक्तः कुतः बाधितार्थबोधकत्वात् इति दोषः कश्चन उक्तः। न च अतात्विकनिषेधबोधकत्वे श्रुतेरप्रामाण्यापत्तिः न च कुतः। इदानीं ब्रह्मभिन्नं यदस्ति जगद्वा जगन्निषेधो वा सः सर्वोऽपि मिथ्याभूतः पदार्थः सः एव यदि अतात्विकः अतात्विकः पदार्थः अतात्विकः इति यदि श्रुत्या उच्यते चेत् श्रुतेः अप्रामाण्यं न आयाति। यद् बाधितमस्ति तद् बाधितत्वेन गृहीतं चेत् तद् ज्ञानं समीचीनं वा असमीचीनं वा? समीचीनमेव। तद्वत् श्रुतिः यद् बाधितमस्ति तद् बाधितत्वेन बोधयति। तावता श्रुतेः अप्रामाण्यप्रसङ्गः किमर्थं? समीचीना एव श्रुतेः श्रुतिः यथाभूतं वस्तु बोधयति। न च अतात्विकनिषेधबोधकत्वे श्रुतेः अप्रामाण्यापत्तिः। ब्रह्मभिन्नं प्रपञ्चनिषेधादिकम् अतात्विकम् अतात्विकम् इति अतात्विकत्वेन बोधयन्त्याः श्रुतेः अप्रामाण्य असम्भवात्। नाम वस्तुतः यद् अतात्विकं ब्रह्मभिन्नं प्रपञ्चनिषेधादिकं वा तत् अतात्विकम् अतात्विकत्वेन वा बोधयन्ति या श्रुतिः तस्या श्रुतेः अप्रामाण्य असम्भवात्। तथा च किञ्जातं मिथ्यात्वघटकीभूतः यः अभावः सः पारमार्थिको वा प्रातिभासिको वा व्यावहारिको वा इति त्रेधा विकल्प्य बहूनि दूषणानि कृतानि एकमपि न सम्भवति इति तेषाम् आशयः। किन्तु तत्र प्रातिभासिकः इति एकं पक्षं विहाय पारमार्थिकत्वे वा व्यावहारिकत्वे वा अद्वैतसिद्धान्ते दोषो नास्ति। अत्र स्थापयिष्यामः भो। श्वः भवन्तः चतुर्वादने आगन्तुं शक्नुवन्ति वा? दिव्यज्योति श्रूयते वा? आम् आम् आम्। श्वः चतुर्वादने भवतां समयः अस्ति वा आगन्तुं? आमाम् आगन्तुं शक्यते। अथवा पर्मिशन् स्वीकर्तव्यं भवति? अहं केवलम् एकवारं रुटीन् पश्यामि अन्यः वर्गः अस्ति वा न वा इति। किञ्चित् दृष्ट्वा मां सूचयतु तदनुसारेण। नास्ति, भविष्यति। तर्हि चतुर्वादने आगच्छतु। तथा चेत् मम दिनत्रयं किञ्चित् मीटिङ्ग् अस्ति, तत्र गन्तव्यं भवति। अतः इदं चतुर्वादने पठामश्चेत् अस्माभिः सार्धपञ्चवादनपर्यन्तं पठितुं शक्यते, दिनद्वये समापयितुं च शक्यते। अतः तदर्थं किञ्चित् यत्नं कुर्वन्तु। आफीस् मध्ये अपि सूचयतु जायिन् कर्तुं, 5 मिनिट्स् पूर्वं यदि ते उद्घाट्य स्थापयन्ति चेत् जायिन् भवितुं सौकर्यं भविष्यति। अहं 5 निमेषं पूर्वमेव। आमां चतुर्वादनात् पूर्वम् आरम्भं करणाय वदामि। तदेव भवतु। स्थापयामः। मायाकल्पितमादृतामुखं शाद्वैतप्रपञ्चाश्रयः सत्यज्ञानसुखात्मकश्रुतिशिखोत्थाखण्डधीगोचरः मिथ्याबन्धविधूननेन परमानन्दैकतानात्मकं मोक्षं प्राप्तैव स्वयं चेते विष्णुर्विकल्पोचितः। स्थापकाय च धर्मस्य
सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते